पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। महान् सन्तोषः भगिनी। रूपक विषये वयं पठन्तः स्मः। रूपकं तद् रूपकम् अभेदो यः उपमान उपमेययोः काव्यप्रकाशः मम्मटः लिखितवान् अस्ति। अत्र उपमान उपमेययोः मध्ये अभेदः अस्ति, भेदः नास्ति इति वदति। अनन्तरम् अभेदः भासते यस्मिन् उपमान उपमेययोः। अत्र पुनः तदेव उक्तमस्ति, यत्र उपमान उपमेययोः मध्ये अभेदः वर्ण्यते तत् रूपकम्। अभेदः इत्युक्ते कः अर्थः इत्युक्ते उपमेयं भिन्नम् उपमानं भिन्नम् इति न। अत्र उपमा अलङ्कारे उपमेयं भिन्नम् उपमानं भिन्नम्। अत्र नायिकायाः मुखं भिन्नं चन्द्रः भिन्नः, तद् उपमालङ्कारः। अत्र रूपकमध्ये अत्र नायिकायाः मुखं चन्द्रः एव, मुखं भिन्नं चन्द्रः भिन्नम् इति रूपकेन भवति। मुखमेव चन्द्रः अत आरोपिता भवति। अतः एक मुख्य विषयः अत्र रूपकमध्ये, रूपकमध्ये उपमानमपि उक्तं भवति उपमेयमपि उक्तं भवति, किन्तु द्वयोः मध्ये सादृश्यम् इति स्थितिः नास्ति। द्वयोः उपमानम् एव उपमेयं, चन्द्रः एव मुखम्। अत्र पूर्ण आरोपिता क्रिया स्पष्टं भवतु, किन्तु उपमानमपि उक्तं भवति उपमेयमपि उक्तं भवति, द्वयमपि श्रूयते। रूपकं रूपितारोपिता विषये निरपहन्वहे इति अस्ति, तदपि वयं गतवर्गे दृष्टवन्तः। अत्र आरोपिता क्रिया, अत्र उपमेयम् अस्ति, उपमेयम् अत्र नायिकायाः मुखम् इति चिन्तयतु, उपमानः अथवा उपमानम् अत्र चन्द्रः। अतः चन्द्रः तद् नायिकायाः मुखे पूर्णतया आरोपिता अस्ति। अतः अत्र मुखम् अनन्तरं चन्द्रः द्वयोः मध्ये भेदः एव नास्ति। नायकः वदति मम नायिकायाः मुखं चन्द्रः एव इति वदति, चन्द्रः एव इति वदति, चन्द्रः इव इति नास्ति। चन्द्रः इव इति वदति चेत् तद् उपमा अलङ्कारः भवति, चन्द्रः एव इति वदति चेत् तत्र रूपक अलङ्कारः। अतः अत्र उपमेयं न निषिद्धम्। अपन्नः वै इत्युक्ते कः अर्थः इत्युक्ते अत्र उपमेयस्य गलितं न भवति, इट् इस् नाट् स्वालोड्, उपमेयम् इस् नाट् स्वालोड्, उपमेयं न निराकृतम्, अत्र निषिद्धः अपि नास्ति। अतः रूपकालङ्कारे उपमेयमपि अस्ति उपमानमपि अस्ति, द्वयमपि वयं द्रष्टुं शक्नुमः। यत्र उपमानचित्रेण सर्वथा उपरज्यते उपमेयमयी भित्तिः तत्र रूपकम् इष्यते, रूपकं मन्यते। चन्द्रालोकः तत्र एतद् लक्षणं वदति। अत्र पुनः एक चित्रं,
चित्रं किम् उपमानचित्रेण अत्रापि पश्यतु रूपकमस्ति उपमानं भिन्नं चित्रं भिन्नम् इति न वदति सः उपमानचित्रेण यदा लक्षणं वदति तत्रैव रूपकं दर्शयति उपमानचित्रेण उपमेयमयी भित्तिः इदानीम् उपमेयमेव भित्तिः भित्तिः इत्युक्ते वाल् तत्र उपमानमिति चित्रं तत्र उपमानचित्रम् उपमानमेव चित्रं तद् उपमेय भित्तेः उपरि रज्यते इति वदति अतः पूर्णतया अत्र उपमेयम् उपमानेन आरोपिता भवति तदेव रूपकम् अन्वयः यत्र उपमेयमयी भित्तिः सर्वथा उपमानचित्रेण उपरज्यते तत्र रूपकम् इष्यते अतः इदानीं अन्यरीत्या कथं वयम् अवगच्छामः इत्युक्ते तत्र भेदः नास्ति उपमानम् उपमेयं द्वयोः मध्ये भेदः नास्ति इति वयम् अवगच्छामः चेत् तत् पर्याप्तं सर्वथापि उपरज्यते सर्वप्रकारेण अस्तु उपमेयम् इति भित्तेः उपरि उपमानम् इति चित्रं पूर्णतया आरोपितम् अस्ति अत्र लक्षणे अपि उक्तमस्ति उपमानचित्रं तद् रूपकम् अत्र चित्रम् अत्र उपमानम् अत्र रूपकम् उपमानं भिन्नं चित्रं भिन्नम् इति अत्र न वर्णितमस्ति अतः रूपकम् उपमेयमयी भित्तिः भित्तिः भिन्ना उपमेयं भिन्नम् इति नास्ति उपमेयम् अनन्तरं भित्तिः द्वयोः मध्ये भेदः नास्ति इति कारणात् उपमेयमयी भित्तिः अपि रूपकम् अनन्तरम् अत्र यत् सर्वं पूर्वमेव वयं दृष्टवन्तः पुनस्मानरीत्या वयं पुनः पठामः उदाहरणं स्वीकुर्मः तव मुखचन्द्रं रम्यम् इति नायकः वदति नायिकायाः कृते तव मुखचन्द्रं रम्यम् अत्र पश्यतु मुखम् एव चन्द्रः तादृश अत्र अतः मुखचन्द्रम् एक रूपकम् किन्तु ये सर्वं वास्तविकं न भवति कविकल्पना एव सः वदति मुखं भिन्नं चन्द्रः भिन्नः इति नास्ति मम नायिकायाः मुखं चन्द्रः इति वदति अत्र रूपकम् अत्र पश्यतु मुखम् उपमेयं तदपि अत्र दृश्यते चन्द्रः उपमानं तदपि दृश्यते अत्र रूपके उपमानम् उपमेयं द्वयमपि उक्तं भवति एषः महाराजः साक्षात् विष्णुः अत्र महाराजः अनन्तरं विष्णुः भिन्नः विष्णुः भिन्नः नास्ति अस्माकं महाराजः साक्षात् विष्णुः अत्र एक रूपकं महाराजः साक्षात् विष्णुः तेन कारणेन रूपकम् अत्र महाराजः भिन्नः विष्णुः भिन्नः इति नास्ति अत्र महाराजः एव विष्णुः साक्षात् विष्णुः इति कारणात् अत्र रूपकं महाराजः उपमेयं विष्णुः उपमानं द्वयमपि अत्र उक्तं भवति शिष्यः गुरुं वचनकुसुमैः अर्चयति वचनानि एव कुसुमानि कुसुमम् इत्युक्ते पुष्पम् अतः वाक्येन वचनेन आराधयति गुरुम् इति अर्थे भवति अत्र वचनम् अनन्तरं कुसुमं द्वयोः मध्ये भेदः नास्ति वचनमेव कुसुमम् अथवा यदा वयं कुसुमेन अर्पयामः तदा शिष्यः गुरुं वचनेन अर्पयति वचनानि एव कुसुमानि इति कारणात् वचन कुसुमैः तद् एक रूपकम् साहित्य संगीत कलाविहीनः साक्षात् पशुः पुच्छ विषाणहीनः तृणं न खादन्नपि जीवमानः तद् भागधेयं परमं पशूनाम् अत्र कविः किं वदति साहित्य संगीत कलाविहीनः एकः पुरुषः सः साहित्यं न इच्छति संगीतं न इच्छति किमपि कलां न इच्छति कलाविहीनः सः
मनुष्य एव नास्ति, सः साक्षात् पशुः इति वदति। किन्तु भेदः कुत्र अस्ति चेत् तस्य पुच्छविषाणहीनः, तस्य पुच्छं नास्ति, अनन्तरं शृङ्गद्वयमपि नास्ति। तादृशः पशुः कः इत्युक्ते यस्य साहित्यविषये रसः नास्ति, सङ्गीतविषये रसः नास्ति, कलाविषये रसः नास्ति। अनन्तरं सः वदति तृणं न खादन्नपि जीवमानः। सः तृणं न खादति, कारणं सः मनुष्यः किल। तृणं न खादन्नपि जीवमानः, किन्तु पशुः तु तृणं खादति एव, किन्तु सः न खादति। अनन्तरं सः वदति तद् पशूनां भागधेयं। सः तृणं खादति चेत् पशूनां कृते तृणं न मिलति किल, अतः तद् पशूनां परमं भागधेयम् इति अत्र कविः वदति। कविः मनुष्यस्य विषये वदति। साहित्ये आसक्तिः आवश्यकी, सङ्गीते आसक्तिः, कलामध्ये आसक्तिः, सर्वं भवति चेदेव मनुष्यः इति तस्य अभिप्रायः। अत्र पश्यतु, साहित्ये सङ्गीतकलाविहीनः साक्षात् पशुः। अत्र पशुः अनन्तरम् एषः ईदृश मनुष्यः, द्वयोः मध्ये भेदः नास्ति इति कविः वदति इति कारणात् अत्र रूपकम्। अयं हि दूर्जटिः साक्षात् येन दग्धाः पुरः क्षणात् अयमास्ते विना शम्भुस्तार्तीकं विलोचनम्। अत्र पश्यतु, एकः कविः वदति, अत्र कविः अनन्तरं तस्य महाराजः इति चिन्तयतु। अयं हि दूर्जटिः, दूर्जटिः इत्युक्ते शिवः। दूर्जटिः अयम्, एषः एव दूर्जटिः, एषः साक्षात् दूर्जटिः इत्युक्ते शिवः। अनन्तरं येन दग्धाः पुरः क्षणात्, एकक्षणमात्रेण, पुरः इत्युक्ते बहुवचनं, नगराणि दग्धाः। अनन्तरम् अयमास्ते, एषः महाराजः। अत्र महाराजः अपि भवितुमर्हति, गुरुः अपि भवितुमर्हति। अयम् इति उक्तमस्ति, अस्माकं कल्पना मध्ये भवतु, अथवा सन्दर्भमनुसृत्य वयं वक्तुं शक्नुमः। अत्र कविः एक गुरुविषये वदति वा अथवा महाराजस्य विषये वदति वा इति। अयम् अस्ति, अस्ति इति उपविशन् अस्ति, आसनम् अस्ति, विना शम्भुस्तार्तीकं विलोचनं। विलोचनम् इत्युक्ते नेत्रं। शम्भोः, शिवस्य तृतीयनेत्रमस्ति, तृतीयनेत्रद्वारा एव सः भस्मं करोति, किन्तु एषः आस्ते उपविशन् अस्ति, किन्तु तस्य तृतीयनेत्रं नास्ति, किन्तु एषः साक्षात् शिवः इति अत्र कविः वर्णयति। अतः दूर्जटिः साक्षात्, अयं दूर्जटिः, अयम् एषः, अनन्तरं दूर्जटिः, द्वयोः मध्ये भेदः नास्ति, एषः साक्षात् शिवः इति कारणात् अत्र रूपकं। किन्तु पश्यतु, अयमपि उक्तम् अस्ति, दूर्जटिः अपि उक्तम् अस्ति, रूपके उपमानमपि उक्तं भवति, उपमेयमपि उक्तं भवति। अस्तु, शम्भुः विश्वमवेत्येष स्वीकृत्य समदृष्टिताम्। अन्येकः शम्भुः, एषः, अत्र अन्वयं कुर्मः चेत्, एषः शम्भुः समदृष्टितां स्वीकृत्य विश्वम् अवति। अवति इत्युक्ते रक्षति, विश्वं रक्षति। कः एषः? महाराजः। अत्र शम्भुः इत्युक्ते, अत्र अयं महाराजः शम्भुः, एषः अत्र अस्ति किल, एषः इत्युक्ते एषः महाराजः शम्भुः, एषः शम्भुः, द्वयोः मध्ये शम्भुः इत्युक्ते शिवः। अत्र भेदः न कल्पितः। अनन्तरं तस्य विषये वर्णनं करोति, सः समदृष्टिताम् अस्ति, तस्य समानतया सर्वेषां व्यवहारः स्वीकृत्य विश्वम् अवति, रक्षति। अस्तु, अतः अत्र अयं शम्भुः अत्र रूपकम् अस्ति। अन्य एक उदाहरणं पश्यामः। अस्य मुखेन्दुना लब्धे नेत्रानन्दे किमिन्दुना, किम् इन्दुना। अत्र पुनः शृङ्गाररसः। नायकः वदति,
अस्याः नायिकायाः मुखेन्दुना लब्धे नेत्रानन्दे अत्र सः मुखं पश्यति, नायिकायाः मुखं, तद् मुखम् इन्दुः एव, चन्द्रः एव, तस्मात् नेत्रे आनन्दं मिलति। यदा तस्याः मुखं दृष्ट्वा आनन्दं मिलति तदा किम् इन्दुना, किमर्थम् अत्र चन्द्रं दृष्ट्वा आनन्दम् अनुभवामि इति सः वदति। यदा साक्षात् नायिकायाः मुखम् इन्दु, मुखं भिन्नम् इन्दु भिन्नम्, इन्दु इत्युक्ते चन्द्र भिन्नं न। महोदय इन्दुना ಏನರ್ಥ? इन्दु इत्युक्ते चन्द्रः, इन्दु उकारान्तपदं तावदेव। गुरुना इन्दु, इन्दुना चन्द्रेण, मुखचन्द्रेण। इदानीं मुखः भिन्नं चन्द्रः भिन्नम् इति न, नायिकायाः मुखमेव चन्द्रः, मुखचन्द्रेण सः आनन्दं प्राप्नोति। कः? नायकः। तदा सः वदति किमर्थम् अहं चन्द्रं पश्यामि, चन्द्रतः किमर्थं मया आनन्दः प्राप्तव्यः इति वदति। अवगतम्? अत्र मुखेन्दुः रूपकं, नायिकायाः मुखं भिन्नम्, इन्दुः इत्युक्ते चन्द्रः। चन्द्रस्य बहु अन्य पर्यायपदानि भवन्ति, अत्र इन्दुः इति एक पर्यायपदम्। अन्य एकं पश्यामः। साध्वीयमपरा लक्ष्मीरसुधा सागरोदिता। अत्र सन्धि विच्छेदं कुर्मः चेत् साध्वी महिला इति कारणात् इयं साध्वी, इयम् अपरा लक्ष्मीः असुधासागरात् उदिता। सुधासागरात् न उदिता, लक्ष्मीः कस्मात् उदिता? सुधासागरात्। यदा अत्र मत्तनं जातम् अमृतप्राप्तिनिमित्तं तस्मिन् समये सा पार्कडलतः सुधासागरात् उदिता लक्ष्मीः। एषा साध्वी, गुणवती महिला, किमपि गृहिणी भवतु, कोऽपि भवतु, सा साक्षात् लक्ष्मीः। अत्र लक्ष्मीः भिन्ना, अत्र एषा गृहिणी भिन्ना इति न, अतः साध्वी सद्गुणयुक्ता, साध्वी भिन्ना न, अनन्तरं लक्ष्मी भिन्ना। इयं साध्वी, इयं लक्ष्मी, इयं महिला साक्षात् लक्ष्मीः इति अत्र वदति। अत्र सुधासागरः असुधासागरात्, किन्तु लक्ष्मी तो सुधासागरात् उदिता, किन्तु एषा साध्वी, एषा महिला सुधासागरात् न उदिता। एषा अपरा लक्ष्मीः, शी इस् अनदर् लक्ष्मी इति अत्र कविः वदति। इयं लक्ष्मी अत्र रूपकम् अस्ति। इयं साध्वी, अपरा लक्ष्मी, सर्वम् अत्र लक्षणमेव। अपरा लक्ष्मी इत्युक्ते लक्ष्म्याः विशेषणम्। अतः इयं लक्ष्मीः तद् रूपकम्, अथवा साध्वी अपि अत्र एक विशेषणम् इति चिन्तयतु, अथवा इयं विशेषणम् इति चिन्तयतु, किमपि भवतु। अस्तु, अत्र लक्ष्मी अनन्तरं साध्वी द्वयोः मध्ये भेदः न कल्पितः इति कारणात् रूपकम्। इदानीं किमपि सन्देहः अस्ति वा, अथवा अवगच्छन्ति वा? सर्वं भिन्न भिन्न उदाहरणानि अत्र एतस्मात् उद्धृतानि काव्यतः, तावदेव। ज्ञानार्थं भवन्तः पठन्तु। ईदृशं परीक्षा मध्ये बहु कष्टेन किमपि न पृच्छन्ति। सामान्यतः चन्द्रः मुखं तादृशमेव पृच्छन्ति, किन्तु यत् किमपि अन्ये किमपि पृच्छति चेत् अपि अस्माकं सामर्थ्यं भवति। कारणं बहु उदाहरणानि अस्माभिः दृष्टानि इति भवन्तु। अयं कलङ्गिन चन्द्रान्मुख चन्द्रोतिरिच्यते। अयं कलङ्गिनः चन्द्रान्मुख चन्द्रोतिरिच्यते। अत्र अन्वयं कुर्मः चेत् अयं मुखचन्द्रः कलङ्गिनः चन्द्रात् अतिरिच्यते।
साक्षात् चन्द्रः कलङ्गिनः अस्ति, तस्य मुखे लक्ष्माणि सन्ति, लक्ष्म इत्युक्ते डाट्स्, तदेव कलङ्गः, सः कलङ्गिनः। किन्तु अयं मुखचन्द्रः, अयम् अत्र महाराजः इति चिन्तयतु, अयं पुरुषः, अयं मुखचन्द्रः अथवा महिला वदति इति चिन्तयतु, नायिका इदानीं नायकं वदति इति चिन्तयतु। सर्वदा किमर्थं नायकः एव नायिकाः विषये वदति, इदानीं नायिका नायकस्य विषये वदति। अयं मुखचन्द्रः, नायकस्य मुखं चन्द्रः एव, तद् अतिरिच्यते, एक्सल्स्, कस्मात् अतिरिच्यते, कलङ्गिनः चन्द्रात् अतिरिच्यते। साक्षात् चन्द्रस्य अपेक्षया अत्र नायकस्य मुखम् अतिसुन्दरम् अस्ति। मुखचन्द्रः, अत्र मुखचन्द्रः एकरूपकम्। अन्ये एकं पश्यामः, सरोजनेत्र पुत्रस्य मुखेन्दुम् अवलोकय पालयिष्यति ते गोत्रमसौ नरपुरन्दरः। इदानीम् एका राज्ञी अथवा महाराज्ञी अस्ति, महाराजं प्रति सा वदति, महाराज्ञी सरोजनेत्र, संबोधनं, हे सरोजनेत्र, अत्र रूपकमस्ति, अत्र महाराजं वदति सरोजनेत्र, तस्य नेत्रद्वयं सरोज एव, भिन्नः नास्ति, सरोज इत्युक्ते कमलम्, अत्र सरोजनेत्र। अनन्तरं पुत्रस्य मुखेन्दुम् अवलोकय, इदानीं पुत्रः अस्ति, द्वयोः पुत्रः अस्ति, राजपुत्रः, पुत्रस्य मुखेन्दुम् अवलोकय, पश्यतु, महाराजं वदति, पुत्रस्य मुखेन्दुः, मुखमेव इन्दुः, इन्दुः इत्युक्ते चन्द्रः, पश्यतु, पालयिष्यति ते गोत्रम् असौ, असौ एषः पुत्रः तव गोत्रं पालयिष्यति, अग्रे नयति, पालयिष्यति। अनन्तरम् एषः नरपुरन्दरः, आवयोः पुत्रः नरपुरन्दरः, पुरन्दरः इत्युक्ते इन्द्रः, नरपुरन्दरः इत्युक्ते अत्र नर इति मनुष्यः, अत्र मनुष्य इन्द्रः इति वदति। नरः भिन्नः, पुरन्दरः, इन्द्रः भिन्नः इति न वदति अत्र राज्ञी, सा वदति आवयोः पुत्रः नरपुरन्दरः, सः पुरन्दरः एव इति। अत्र नरपुरन्दरः एक रूपकं, सरोजनेत्र एक रूपकं, मुखेन्दु एक रूपकं। कारणम् अत्र नेत्रम् अनन्तरं सरोजं कमलं द्वयोः मध्ये भेदः नास्ति इति अत्र भवति। अनन्तरं मुखं, पुत्रस्य मुखम् अनन्तरम् इन्दु, अत्र भेदः नास्ति। अनन्तरम् अत्र पुत्रः इन्द्रः अनन्तरं मनुष्यः, तत्रापि भेदः नास्ति इति कारणात् अत्र रूपकं, रूपकत्रयम् अस्ति। अन्ये एकं पश्यामः, किसलयकरैर्लतानां करकमलैः कामिनां मनोजयति, नलिनीनां कमलमुखैः मुखेन्दुभिः योषितां मदनः। अत्र एक मालावत् बहूनि रूपकपदानि अत्र सन्ति। अत्र शृङ्गाररसः, योषितां मदनः कामिनां मनोजयति, योषिताम् इत्युक्ते युवती नायिकायाः इति, मदनः कामः, लव्, कामिनां मनोजयति, कामि अत्र नायकस्य मनः जयति, विन् करोति, अत्र विवरणं करोति। किसलयकरैः, अत्र नायिकायाः करः किसलयः, किसलय इत्युक्ते टेण्डर् शूट्, लतानां किसलयः, लता भवति तस्य टेण्डर् शूट् भवति किल, तदेव नायिकायाः करः, करकिसलैः। अत्र एक करकिसल, अत्र एक रूपकमस्ति। अनन्तरं करकमलैः, केवलं किसलेन, नायिकायाः करः कमलम्, अतः
करकमलः करकमलं तदपि एकरूपकम् अत्र करः भिन्नः नास्ति कमलं भिन्नम् इति नास्ति तादृशमेव करः भिन्नम् इति भिन्नः इति नास्ति अनन्तरम् अत्र किसलयः भिन्नः इति नास्ति अनन्तरं नलिनीनां कमलमुखैः तस्याः नायिकायाः मुखं कथमस्ति इत्युक्ते कमलमेव कमलमुखैः कमलमेव मुखं कमलमुखैः अनन्तरं मुखेन्दुभिः तस्याः मुखं चन्द्रः एव मुखेन्दुभिः तादृशी अत्र नायिका नायकस्य मनः जयति इति कविः वर्णयति शृङ्गाररसे अनन्तरं इदानीम् अत्र रूपकविषये वयं पठितवन्तः किमपि सन्देहः अस्ति वा सन्देहः अस्ति चेत् कृपया पृच्छतु नो चेत् वयं अग्रे गच्छामः किमपि सन्देहः अस्ति वा एक एव विषयः रूपकम् इत्युक्ते उपमानम् उपमेयं द्वयमपि उक्तं भवति पुनः उपमानम् उपमेयं द्वयोः मध्ये भेदः नास्ति उपमानम् अनन्तरम् उपेयं द्वयोः मध्ये अभेदः अस्तु अग्रे गच्छामः वा सन्देहः नास्ति चेत् इदानीम् अतिशयोक्तिं गच्छामः अस्तु अतिशयोक्ति हैपरबोल अतिशयोक्ति अत्र उपमेयम् उपमाने निर्गीय भवति स्वालोड् अतः उपमेयम् अनुक्तं भवति उपमालङ्कारे उपमानम् अपि उक्तं भवति उपमेयम् अपि उक्तं भवति द्वयोः मध्ये साम्यम् अस्ति इति वदति रूपके उपमानमपि उक्तं भवति उपमेयमपि उक्तं भवति किन्तु द्वयोः मध्ये किमपि भेदः नास्ति अभेदः इति वदति इदानीम् अग्रिम स्टेप् अतिशयोक्ति मध्ये उपमेयमेव नास्ति केवलम् उपमानमेव तदेव अतिशयोक्ति अतः तादृशं यत्र उपमेयं पूर्णतया गलितं भवति स्वालोड् अत्र उपमानमेव उक्तं भवति तत्र अतिशयोक्ति अलङ्कारः इतोपि उदाहरणानि पश्यामः चेत् स्पष्टं भवति उपमेयम् उपमानेन निर्गीय भवति निर्गीय इति स्वालोड् उपमान उपमेयोः मध्ये अध्यवसानात् उपमानमेव अवशिष्यते अध्यवसानम् इत्युक्ते स्वालोड् अस्तु अतिशयोक्ति अलङ्कारे उपमेयः उपमानेन विलीनः भवति समानः विषयः तद् न दृश्यते एव उपमेयं नास्ति अत्र उपमेयं न दृश्यते न अत्र उक्तः भवति उपमेयस्य प्रयोगः नैव भवति सर्वम् उपमानमेव यथा उदाहरणं पश्यामः यथा पश्य नीलोत्पलद्वन्द्वात् निस्सरन्ति शिताः शराः शृङ्गाररसे नायिकाः विषये वदति पश्य तस्य मित्रस्य समीपे वदति पश्यतु पश्य नीलोत्पलद्वन्द्वात् निस्सरन्ति शिताः शराः इदानीं नीलोत्पलम् इत्युक्ते लोटस् ब्लू लोटस् नीलोत्पलद्वन्द्वात् निस्सरन्ति इदानीं नीलोत्पलद्वन्द्वं नायिकायाः नेत्रद्वन्द्वम् अतः सः नायिकायाः नेत्रद्वन्द्वम् इति अत्र न उक्तमेव नायिकायाः नेत्रं नीलोत्पलम् अतः नीलोत्पलद्वन्द्वात् शराः तदपि कीदृशशराः शरा इत्युक्ते अत्र सैट् शिताः शार्प् निस्सरन्ति बहिः आगच्छन्ति स कटाक्षं यच्छति इति चिन्तयतु अतः अत्र नेत्रद्वयं न उक्तं पूर्णतया तदेव उपमेयम् अत्र नीलोत्पलद्वन्द्वम् उपमानम् उपमानेन उपमेयः गलितः भवति स्वालोड् अतः अत्र अतिशयोक्ति अलङ्कारः
अत्र उपमेयं नेत्रयुगलम् इस् swallowed by उपमानं नीलोत्पलयुगलम्. युगलम् इत्युक्ते the twin. उपमेयम् is not mentioned in अतिशयोक्ति. रूपके उपमानम् उपमेयं द्वयमपि उक्तं भवति. अनन्तरम् अत्र उपमालङ्कारे अपि द्वयमपि उक्तं भवति. किन्तु अतिशयोक्ति मध्ये उपमेयम् अनुक्तं भवति. केवलम् उपमानमेव उक्तं भवति. सत्यं सत्यं किं? नायिकायाः मुखमेव सत्यं किल. तत्र आरोपितकमलं वा यत् सर्वम् अथवा नेत्रमेव सत्यं किल. तत्र नीलोत्पलं सत्यं वा? न, असत्यं. सत्यम् उपमेयं नेत्रयुगलम् is swallowed by कविकल्पितम् असत्यम् उपमानं नीलोत्पलयुगलम्. ये सर्वं कवि राज्ये भवति. दिस् हैपेन्स् ओन्ली इन् कवीनां लोके, नाट् इन् रियल् लैफ्. किन्तु चमत्कारम् आनयति. अन्य एकं पश्यामः. त्वत् सूक्तिषु सुधा राजन् भ्रान्ताः पश्यन्ति तां विदौ. एक कविः वदति महाराजं प्रति. किं वदति इत्युक्ते, अन्य भ्रान्ताः जनाः विदौ, विदौ इत्युक्ते चन्द्रे पश्यन्ति, सुधां पश्यन्ति. किन्तु सुधा कुत्र अस्ति इत्युक्ते स्वसूक्तिषु हे राजन् सुधा अस्ति, माधुर्यम् अस्ति. तद् अजानन् भ्रान्तजनाः सुधाम् अत्र चन्द्रे पश्यन्ति इति वदति. हे राजन्, तव भाषणेषु सुधा अमृतमस्ति. तत् अजानन्तः भ्रान्ताः जनाः तां सुधां चन्द्रे पश्यन्ति. अथ उपमानं सुधा, उपमेयं मधुरता, तस्य भाषणे विद्यमान मधुरता तदनुक्तं भवति. केवलं सुधा इति वदति. सूक्तिषु सुधा अस्ति. सूक्तिषु अमृतम् अस्ति वा? अमृतम् एक उपमानमेव. अस्तु, अन्य एक उदाहरणं पश्यामः. सौदाग्राणि पुरस्यास्य स्पृशन्ति विदुमण्डलम्. विदुः, विदुः इत्युक्ते चन्द्रः. चन्द्रमण्डलं स्पृशन्ति. कानि स्पृशन्ति इत्युक्ते सौदाग्राणि. सौदाग्राणि इत्युक्ते एक मैन्सन्, भवनम् अस्ति. भवनस्य शिखरं, टाल् स्ट्रक्चर्. तद् बहु उन्नतमस्ति शिखरं. तद् विदुमण्डलं स्पृशति. पुरस्य अस्य, पुरः इत्युक्ते नगरस्य, नगरस्य भवनानि மகோதயா நான் திருஷ்யதே மகோதயா. கீழே ரொம்ப கீழே போயிட்டு கொஞ்சம் மேல போகணும். ஸ்லைடு इदानीं दृश्यते वा? आम् महोदय. सौदाग्राणि पुरस्यास्य स्पृशन्ति विदुमण्डलम्. विदुमण्डलम् इत्युक्ते चन्द्रमण्डलं. विदु इत्युक्ते चन्द्रः. अनन्तरम् अत्र कविकल्पना एव. अत्र नगरं भवति चेत् तत्र उन्नतानि भवनानि भवन्ति किल. सः वर्णयति अत्रत्य उन्नतानि भवनानि अत्र चन्द्रमण्डलं स्पृशन्ति. इति साध्यं वा? असाध्यम्. अतः एव अतिशयोक्ति. सौदाग्राणि, अत्र भवनानां पुरस्य अस्य पुरस्य नगरस्य सौदाग्राणि भवनानां शिखराणि स्पृशन्ति विदुमण्डलं, स्पृशन्ति चन्द्रमण्डलम् इति वदति. तत् सर्वम् अतिशयोक्ति. त्वयि दातरि राजेन्द्र स्वर्द्रुमान् न आद्रियामहे. एकः कविः वदति, राजानं वदति. त्वयि दातरि, सतिसप्तमी. त्वयि दातरि राजेन्द्र, हे महाराज, भवान् तो दाता अस्ति. दाता इति गिवर्, डोनर्. त्वयि दातरि सति वयं किमर्थं स्वर्द्रुमां कल्पतरुम् आद्रियामहे. तस्य समीपे किमर्थं वयं गच्छामः? कल्पतरुः यत् वयम् इच्छामः तद् ददाति. कल्पतरुः ददाति.
तदेव तस्य वैशिष्ट्यं। किन्तु एषः वदति ये राजाः ये राजन् भवान् अस्ति, भवान् तु तादृश दाता अस्ति, अतः वयं किमर्थम् अत्र याचामः? अत्र स्वर्ग इत्युक्ते स्वर्गद्रुमान् इत्युक्ते कल्पवृक्षः, कल्पवृक्षं वयं किमर्थं याचामः? भवान् अस्ति किल, अतः एतद् अतिशयोक्ति। इदानीम् अत्र राजा कीदृश दाता इत्युक्ते सः कर्पकवृक्षः, द्वयोः मध्ये भेदः नास्ति, तादृशः इति अतिशयोक्ति। हे राजेन्द्र, त्वयि दातरि, दातरी सति, सति सप्तमी प्रयोगः, दातरी सति वयं स्वर्द्रुमात् कल्पवृक्षात् आद्रियामहे। त्वयि दातरी राजेन्द्र स्वर्द्रुमात्, अत्र सन्धिकारणात् द्रुमान् अभवत्। त्वयि दातरी राजेन्द्र स्वर्द्रुमान् न आद्रियामहे। वयं यदा अत्र भवान् अस्ति, भवान् बहु प्रसिद्धः अथवा अधिकं ददाति दाता, अतः भवान् अस्ति चेत् किमर्थं वयम् अत्र कल्पतरु समीपे किमपि वयं याचामः इति अत्र अतिशयोक्ति। अनन्तरम् आलिङ्गन्ति समं देव ज्यान् शरश्च पराश्च ते। आलिङ्गन्ति समं देव ज्यान् शरश्च पराश्च ते। अत्र पश्यतु, ज्या अत्र कः अर्थः इत्युक्ते एक चापः अथवा धनुः अस्ति, धनुः तत्र एक ट्वैन् अस्ति किल, तदेव ज्या। अन्य ज्या इत्युक्ते पृथ्वी, अत्र अर्थद्वयम् अस्ति। इदानीम् आलिङ्गन्ति समं ये देव महाराज, पराः ते, पराः ते के ते शत्रवः अत्र जाम् आलिङ्गन्ति, जाम् आलिङ्गन्ति इत्युक्ते जां पृथ्वीम् आलिङ्गन्ति इत्युक्ते मरणं प्राप्नुवन्ति। अनन्तरं कदा इत्युक्ते यदा देव भवान् शराः, अत्र शरः इति किल बाणः, अत्र ज्याम् अत्र धनु मध्ये योजयति, तत् क्षणमेव अत्र भवतः 4 जनाः मरणं प्राप्नुवन्ति इति वदति। अत्र पश्यतु, एषः इदानीं बाणः बहिः एव न गतः, सः बाणं स्वीकृत्य अत्र चापे युज्यति, तत् क्षणमेव अत्र तस्य शत्रुजनाः ये दूरे सन्ति ते मरणं प्राप्नुवन्ति। ये सर्वम् अतिशयोक्ति। कदा एतद् बाणम् अत्र हिट् कृत्वा तदनन्तरं मरणं भवति चेत् तद् भिन्नविषयः। इदानीं सः लोड् करोति एव, इदानीं फैरिङ्ग् एव न अभवत्, तद् लोड् समये एव अत्र शत्रुः मरणं प्राप्नोति इति वदति। सर्वम् अतिशयोक्ति। आलिङ्गन्ति इत्युक्ते अत्र मरणं प्राप्नोति, अत्र स्पर्शनं भवति इति अर्थे भवति। यास्यामि उदिते तन्व्याः वलयो अभवत् ऊर्मिका। पश्य, शृङ्गाररसः। अत्र तन्वी अस्ति, तन्वी इत्युक्ते नायिका, अनन्तरं नायकः अस्ति। नायकः किं वदति? यास्यामि इति वदति, अहं गच्छामि, अहम् इदानीं दुबाई नगरं गच्छामि। चिन्तयतु, यास्यामि इति उदिते सति सप्तमी सः केवलं वदति, अहम् इदानीं बहु दूरं मया गन्तव्यम् इति उदिते सति तन्व्याः नायिकायाः अत्र अङ्गुलीयकं तद् रिङ्ग् किम् अभवत्? वलयल् अभवत्, कङ्कणम् अभवत्। अर्थः कः? सा इदानीं तस्याः रिङ्ग् ऊर्मिकाम् हस्ते धरितुं शक्नोति, तादृशी सा स्लिम् अभवत् इति अर्थे अतिशयोक्ति। वलयः जातः, वलयः इत्युक्ते बेङ्गल्स्, कङ्कणम्। इदानीम् ऊर्मिका
अङ्गुलीयकं इदानीं कङ्कणं जातम् इत्युक्ते सा हस्ते धरितुं शक्तवती चेत् तावन्ती अत्र एतत् तन्वी सा अभवत् इति सर्वं एक अतिशयोक्ति। तदेव इदानीं सः न गतवान् एव। एकविषयं पश्यतु, नायकः केवलम् उक्तवान् एव उदिते सति, सः इदानीं गतवान् वा यत्र कुत्रापि न, तत्र एव पुरतः एव तिष्ठति, किन्तु उदिते सति सा दुःखकारणात् सा स्लिम्, यावन्ती स्लिम्, तस्य ऊर्मिका इदानीं वलयः जातः। अस्तु, इदानीम् अत्र किमपि सन्देहः अस्ति वा? अत्र पश्यतु, पुनः वदामि। यास्यामि इत्युक्ते गच्छामि, यानं वदति किल तदेव यास्यामि इति उदिते कः वदति? नायकः वदति। अत्र नायिका अस्ति, अत्र नायकः अस्ति, शृङ्गाररसः। नायिकायाः समीपे सः नायकः वदति अहम् इदानीं गच्छामि, बहु दूरं गच्छति इति चिन्तयति, कल्पना एव, बहु दूरं अहं गच्छामि इति वदति। तत्क्षणे तस्याः दुःखं जातम्। इदानीम् एतत् नायकः समीपे न भवति किल, अतः नायिकायाः दुःखं भवति। यद् दुःखम् इति वदामः चेत् सा सो एमाशियेट्, तस्याः शरीरं बहु थिन् जातः। यत् थिन् इत्युक्ते तस्याः एतत् अङ्गुलीयकम् अस्ति किल, रिङ्ग्, तद् सा इदानीं एतद् वळयल् इव, वळयल् इत्युक्ते तमिळ् वळयल् अस्ति किल, तदेव वळय संस्कृतेपि वळयल् इत्युक्ते। யாஸ்யாமின்னா என்னங்க அர்த்தம்? தமிழ்ல என்ன அர்த்தம்? யாஸ்யாமி போறேன் யாஸ்யாமி வர்த்தமான காலः, நான் போகிறேன், போகிறேன், तदेव गच्छामि। अतः तेन कारणेन सा सो स्लिम् अभवत्, तस्याः सर्वम् असाध्यमेव, कविकल्पना एव, सा भवति वा तादृशं न भवति, किन्तु सर्वम् तेन कारणेन अतिशयोक्ति। अत्र चमत्कारः आनयति, तस्याः दुःखं यावत् सा इदानीं यावत् मलिना जाता इति अर्थे भवति। स्पष्टं वा? यास्यामि इत्युक्ते गच्छामि, तेन कारणेन वळयल् என்ன ஆச்சு? வளையல் ஒன்றும் இல்ல, விரல், அந்த மோதிரம், அங்குலியக்கம், ஊர்மிகா இत्युक्ते அங்குலியக்கம், ரிங், ஃபிங்கர்ல போடுற ரிங், அது அத வளையலா போட்டுக்க முடியாது. உடம்பு ஒல்லியா போனதுனால அப்ப நழுவி விழுந்தா கூட பரவாயில்லையா, விழுந்தத அவ வளையலா போட்டுக்க முடியுது. See, you have to just imagine, அவளுடைய வளையல் அது கீழே நிச்சயமா விழுந்துட்டு, ஏன்னா வளையல் இப்போ அவளுடைய அந்த மோதிரத்தை அவ வளையலா போட்டுக்க முடியுதுன்னு அந்த அளவுக்கு தின்னாயிட்டா. ரொம்ப டூ மச்சா இருக்கு மகோதயா. அதே அதிசயோக்தி. அது என்ன, யாஸ்யாமி வளையல மோதிரமா போட்டுட்டா, வளையல மோதிரமா போட்டுட்டா. இல்லம்மா, மோதிரத்தை வளையலா போட்டுட்டாமா. அந்த மோதிரம் போடுற அளவுக்கு கை ஒல்லியா போயிடுச்சு, கை ஒல்லியா போயிடுச்சு, மோதிரத்தை வளையலா போடுற அளவுக்கு கை ஒல்லியா போயிடுச்சு. என்ன காரணம்னு கேட்டா சிங்கார ரசம். நாயக யாஸ்யாமி உதித்தே சதி, அவன் என்ன போகல, போயான்னு ஏதோ துக்கம் எல்லாம் இல்ல. இங்க சொன்ன உடனேயே அவ அவ்வளவு தின்னாயிட்டா, பிகம் சோ தின் தட் அவளுடைய ரிங்க வந்து அவ வளையலா போட்டுக்கிற அளவு தின்னாயிட்டான்னா பிரிவோட சோகம் இல்லையா? சோகம். ஆமாமா, பிரிவோட சோகம். இல்ல பிரிவு ஆனா சோகம்மா, பிரிவு ஆகவே இல்லையே, இங்கதான் எடுத்தாப்புலதான் நிக்கிறாங்க. யாஸ்யாமி இது உதித்தே சதி, அங்கதான் நீங்க வந்து அதிகம் சமத்காரம். அவன் பிரிஞ்சு போயிட்டான்னா கூட நீங்க சரின்னு சொல்லலாம், விரதாபகன்னு சொல்லலாம், விரக தாபகன்னு. இங்க இருக்காரு யாஸ்யாமி வர்த்தமான, யாஸ்யாமி இது உதித்தே சதி, சதி சப்தமி, தஸ்ய வளைய பூத் ஊர்மிகா, ஊர்மிகா வளையலாயிடுத்து. யாரோட கற்பனை செய்யுது? காளிதாசா? யார் கற்பனை தெரியல, அது காளிதாசா இருக்கலாம். காவியத்தக எத்து மிரத்தி தத்து எவ்வளவு ஹை இமேஜினேஷன். ஹை இமேஜினேஷன்.
அந்த கற்பனை வந்து வளையல் ரிங்கு போய் வளையல் எவ்வளவு தூரத்தை அதை சுருக்கி பெருக்கி எல்லாம் பண்றாங்க. ஆமா அவ ஒரு பெரிய வளையல் பொருளை அவ சுருக்கி, அவ இவளோட அவ கையை சுருக்கி வளையல பெருக்கி எல்லாம் பண்ணி வளையல் எப்படி கேட்க வேண்டாம், வளையல வித்துடலாம் அவ. ஏன்னா ரிங்க வளையல் ஆகிடுச்சு இப்போ, வளையல் யூஸ்லெஸ். யாருக்குமே இந்த மாதிரி எல்லாம் தோணவே தோணாது. வளையல் ஒட்டியானமா போட்டுக்கலாம். வளையல் அம்மாவோட கற்பனை ரொம்ப அற்புதமா இருக்கு. போட்டுக்கலாம், கரெக்ட். ரிங்கே ஒட்டியானமா போட்டுக்கலாம் போல இருக்கு. இது பேரு சபலாத் ஷோக்தின்னு பேரு. அஸ்து காவிய ஆஸ்வாதனாर्थं एतत् अलङ्कारः कियत् चमत्कारः आगच्छति पश्यतु, सर्वेषां मुखे आनन्दः भवति. பிரமாதம். நீங்க சொன்ன அப்புறம் தான் புரியுறது. நீங்க சொன்ன அப்புறம் தான் புரியுறது. बहु बहु अधिक विषयाः सन्ति. தமிழ்ல கேட்டது சார் கிட்ட. उत्तममेव किन्तु अत्र अहं संस्कृतेनापि वदामि, यत्र न अवगतं चेत् तत्र पृच्छतु, अहं पुनः वदामि. कदाचित् तमिळ्भाषायां वदामि, किन्तु अन्ये जनाः अपि सन्ति तत्र. अस्माकं गणे केचन जनाः तमिळ् न जानन्ति, तादृशाः अपि सन्ति. अतः वदामि. इदानीम् अवगतं किल? इदानीम् अन्ये एक अत्र अतिशय किम् इत्युक्ते, सः न गतवान् एव, साक्षात् पुरतः एव अस्ति. यास्यामि इति उदिते सति तत् क्षणमेव तस्याः ऊर्मिका पलयः जातः. ஆனா படிக்கும்போது புரிய மாட்டேங்குது ஜி. நீங்க படிக்கும்போது அர்த்தமே புரிஞ்சு போயிடுறது. நீங்க சொல்ற ஆக்சென்ட் இருக்கு இல்லையா, அதுலயே அர்த்தம் புரிஞ்சு போயிடுறது. விளக்காமலே ஓ அப்படின்னு அழுத்துறீங்களா, அதுவே புரிஞ்சு போயிடுறது. वयं पुनः पुनः पठामः चेत् अनन्तरं किञ्चित् एतदपि आवश्यकं, पदपरिचयः अपि आवश्यकः. अधिकं पठामः चेत् भवति. உச்சரிப்புல புரிஞ்சு போயிடுறது. நீங்க அந்த ஸ்ட்ரெஸ் பண்ணி சொல்றீங்க இல்லையா, அப்ப அந்த அர்த்தம் புரியுது. நாங்கள படிச்சா புரிய மாட்டேங்குது. पुनः पुनः पठनेन सर्वं साध्यं भवति. अस्तु, अग्रे गच्छामः वा? समीचीनं जि, गच्छामः. उत्तमम् उत्तमं, गच्छामः. अर्थान्तरन्यासः. अर्थान्तरन्यासमध्ये तदपि बहु प्रसिद्धः. अस्माकं सूक्ति सर्वम् अर्थान्तरन्यासः बहु अधिकम् अस्ति सूक्तिषु. अनन्तरं बहु प्रसिद्धः एव. अत्र कः विषयः इत्युक्ते, कविः किमपि एकसूक्तिं वदति, तदनन्तरं तस्य समर्थनं करोति. कविः एव समर्थनं करोति. एक सूक्तिः किमपि वदति, तस्य समर्थनं करोति. ही एस्टाब्लिशेस् दट् वन by another statement. एक statement, general statement. It can be, the statement can be general or can be specific. सामान्य उक्तिः भवितुम् अर्हति अथवा विशेष उक्तिः भवितुम् अर्हति, विशेषः अपि भवितुम् अर्हति. किमपि भवतु, सः कविः प्रथमम् एक स्टेट्मेंट वदति, तदनन्तरं तस्य समर्थनं करणीयं किल. सः समर्थनं करोति. यदा समर्थनं करोति तत्र एकः विषयः अस्ति. पूर्व स्टेट्मेंट जेनेरिक अस्ति चेत्, जनरल अस्ति चेत् तस्य समर्थनं स्पेसिफिक स्टेट्मेंट द्वारा करणीयं. पूर्व स्टेट्मेंट अत्र स्पेसिफिक भवति चेत् तस्य समर्थनं जनरल द्वारा करणीयं. सामान्यस्य समर्थनं विशेषद्वारा, विशेषस्य समर्थनं सामान्यद्वारा, विपरीतं भवितव्यम्. अत्र एक अलङ्कारः अस्ति, तस्य लक्षणम् ईदृशमस्ति, तदा एव एतत् अर्थान्तरन्यासः भवति. अतः एक तस्य स्वरूपम् अवगच्छामः. अत्र एक कविः एक स्टेट्मेंट वदति, सः तद् सामान्य उक्तिः भवितुम् अर्हति अथवा विशेष स्पेसिफिक उक्तिः भवितुम् अर्हति. स्पेसिफिक इन्सिडेंट्स् आर् जनरल इन्सिडेंट, तस्य समर्थनं करोति सः. समर्थनं यदा सः समर्थनं करोति तद् विपरीतं करोति. विपरीतम् इत्युक्ते अर्थे विपरीतम् इति न. पूर्वम् if it is a samanya statement, then he justifies this by a specific statement.
Purvam, if he has made a specific statement, then he justifies that by a samanya statement. अस्तु अग्रे उदाहरणानि पश्यामः चेत् सम्यक् अवगमनं भवति. उक्तिः अर्थान्तरन्यासः स्यात् सामान्यविशेषयोः. अत्र सामान्यः भवति अनन्तरं विशेषः भवति. अस्तु, सामान्यं वा विशेषः वा तद् अन्येन समर्थ्यते. मम्मटः उक्तवान् तद् अन्येन. इदानीं सामान्यं भवति चेत् तस्य समर्थनं विशेषेण, विशेषः भवति चेत् तस्य समर्थनं सामान्येन. मम्मटः लिखितवान् अस्ति. यत्तु सः अर्थान्तरन्यासः तदेव अर्थान्तरन्यासः. पुनः यदा समर्थनं करोति तद् साधर्म्येण वा अथवा इतरेण वा भवितुम् अर्हति. साधर्म्येण अथवा अन्यथा इतरेण. साधर्म्यम् इत्युक्ते पूर्वम् एक स्टेट्मेण्ट् अस्ति, तद् पासिटिव् स्टेट्मेण्ट् अस्ति, तस्य समर्थनं करोति स्पेसिफिक् इति चिन्तयतु. तदपि पासिटिव्. अत्रापि पासिटिव् स्टेट्मेण्ट्, अत्रापि पासिटिव् स्टेट्मेण्ट् अस्ति चेत् सः साधर्म्यम्. इदानीं पूर्वं सः पासिटिव् स्टेट्मेण्ट् वदति, तस्य समर्थनं एक नेगेटिव् स्टेट्मेण्ट् द्वारा वदति इति चिन्तयतु. यदा सः नेगेटिव् वदति चेत् अन्य एक नेगेटिव् अत्र भवति एव. अतः टु नेगेटिव्स् मेक् अ पासिटिव्, किन्तु स्टेट्मेण्ट् इस् अ नेगेटिव्. तद् इतरेण साधर्म्यं नास्ति. अत्र तत् अन्यरीत्या भवति. वैधर्म्यम् इति वक्तुं शक्नुमः. अतः तद् सर्वम् उदाहरणं पश्यामः चेत् वयम् अवगच्छामः. किन्तु अस्माकं स्तरे तावत् ज्ञानं न अपेक्षितं. केवलम् एक स्टेट्मेण्ट् अनन्तरं तस्य समर्थनम्, अनन्तरं स्टेट्मेण्ट् यदा सर्वं अनन्तरं पश्यतु. यदा कोर्ट् मध्ये यदा भवति तदा अत्र भवति. कोर्ट् मध्ये अत्र वकील् अड्वकेट् किं वदति, मम एषः कैंडिडेट सः निरपराधी इति वदति. कः? डिफेन्स्. प्रथमं किं वदति? एषः निरपराधी. तदनन्तरं समर्थनं करोति, केन कारणेन निरपराधी इति सः समर्थनं करोति, डिफेन्स् अधिवक्ता. इदानीम् अत्र प्रासिक्यूशन् सः किं वदति? सः अधिवक्ता किल, सः किं वदति? न एषः अपराधी. अनन्तरं सः समर्थनं करोति, केन कारणेन अपराधी. अतः प्रथमं स्टेट्मेण्ट् देन् समर्थनम्. अत्र अर्थान्तरन्यासः अपि तादृशमेव भवति. अतः यत् प्रथमम् उक्तं तद् स्टेट्मेण्ट्, अनन्तरं परे यत् उक्तं तद् समर्थनं. तद् स्पेसिफिक् भवतु, तत्र किमपि सन्देहः न भवतु. आरम्भे एक स्टेट्मेण्ट् भवति, अनन्तरं परे समर्थनं भवति. पूर्वं स्टेट्मेण्ट् उक्तिः, तदनन्तरं समर्थनं, तदेव आर्डर्. अनन्तरं पूर्वं यत् स्टेट्मेण्ट् तत् केन् बि ए जनरल् स्टेट्मेण्ट् आर् स्पेसिफिक् स्टेट्मेण्ट्. तत् स्टेट्मेण्ट् सामान्यं भवितुम् अर्हति अथवा विशेषः भवितुम् अर्हति. विशेषः इत्युक्ते स्पेसिफिक् स्टेट्मेण्ट् भवितुम् अर्हति. यदा स्टेट्मेण्ट् सामान्यं भवति चेत् समर्थनं विशेषद्वारा भवितव्यम्. A general statement has to be justified by a specific statement. Specific incident must be mentioned. If the original statement is specific, then you justify that by a general statement. तदेव अर्थान्तरन्यासस्य एक लक्षणम्. अस्तु, सामान्यं वा विशेषः वा तद् अन्येन समर्थ्यते. मम्मटः लिखितवान् अस्ति. यत्तु सः अर्थान्तरन्यासः साधर्म्येन इतरेण वा. अस्तु, सामान्यद्वारा विशेषस्य समर्थनं, विशेषस्य द्वारा सामान्यस्य समर्थनम् इति द्विविधा भवति. पुनः समर्थनमपि साधर्म्येन वा वैधर्म्येन वा इति द्विधा भवति. Both are in the same boat. Both positive, both negative, साधर्म्यम्. एक स्टेट्मेंट पॉजिटिव, अन्य स्टेट्मेंट इज एस्यूम्ड बाय अनदर नेगेटिव स्टेट्मेंट, दैट्स वैधर्म्यम्. तद् उदाहरणं पश्यामः चेत् सुलभं भवति. अत्र पश्यामः. अत्र अहं कलर कोड कृतवान् अस्मि. अत्र हरित
वर्णेन लिखित स्टेट्मेंट विशेषः भवति। अनन्तरम् अत्र पर्पल् वर्णेन लिखित स्टेट्मेंट सामान्यः भवति। अतः भवतां कष्टमेव न भवति। कारणं स्टेट्मेंट विशेषः अपि भवितुम् अर्हति, सामान्यः अपि भवितुम् अर्हति। किन्तु एतद् अस्मिन् एतद् मध्ये उदाहरणे स्टेट्मेंट विशेषः, अतः तस्य समर्थनं सामान्यः जनरल भवति। अतः एव द्रष्टुं शक्नुवन्ति अत्र वर्णभेदः अस्ति। ग्रीन् इत्युक्ते विशेष, अनन्तरं एतद् पर्पल् इत्युक्ते सामान्य। तद् अस्माकं ज्ञानार्थम् अहं कृतवान्। अत्र काव्येषु सर्वं वयम् अपेक्षां कर्तुमेव न शक्नुमः। चोरः सः आरक्षकैः गृहीतः। चोरः लवणं पीतवान् जलं पिबेत्येव, अत्र समर्थनं करोति। एकः भ्रष्टः चोरः किमपि अकार्यं कृतवान् अस्ति, तेन कारणेन आरक्षकैः गृहीतः। तद् एकः विशेष उक्तिः, तस्य समर्थनं करोति। लवणं पीतवान् जलं पिबेत्येव। यः लवणं पिबति सः जलं पीतवान् इत्युक्ते कार्यं करोति चेत् तस्य एतत् फलम् अनुभवति एव इति अर्थे। अतः द्वयमपि साधर्म्येन आरक्षकः गृहीतः कारणं, अनन्तरम् अत्र लवणं पीतवान् अनन्तरं जलं पिबति, एतत् सर्वं समान। अत्र किमपि नेगेटिव् नास्ति, अथवा द्वयमपि नेगेटिव् किमपि स्वीकरोतु, अत्र वैधर्म्यं नास्ति इति कारणात् साधर्म्येन समर्थनं। एतत् सर्वं जनरल्, तद् परीक्षा मध्ये किमपि न पृच्छन्ति। एतद् भवन्तः जानन्ति चेत् तद् पर्याप्तम्। एतत् साधर्म्यं वा वैधर्म्यं वा एतत् सर्वं कोऽपि न पृच्छति। उक्तिः अर्थान्तरन्यासः, कोळ्यानन्दः उदाहरणं ददाति। उक्तिः अर्थान्तरन्यासः स्यात् सामान्य विशेषयोः अनुमानाद्यम् अतरत् दुष्करं किं महात्मनाम्। अत्र कोळानन्दः अपेदीक्षितः तस्य ग्रन्थे लिखितवान् अस्ति। उक्तिः यद् वदति स्टेट्मेंट अर्थान्तरन्यासः स्यात् सामान्य विशेषयोः, सामान्य अनन्तरं विशेष द्वयोः मध्ये। अतः उदाहरणं ददाति। हनुमान् अब्धिम् अतरत्। अतरत् इत्युक्ते तीर्तवान्, क्रास्ड्, जम्प्ड्, लङ्कितवान्। हनुमान् अब्धिम् इत्युक्ते समुद्रं। दुष्करं किं महात्मनां, महज्जनानां दुष्करं न असाध्यम् इति किमपि नास्ति। अत्र दुष्करं किं महात्मनाम् एतद् जनरल स्टेट्मेंट। हनुमान् अब्धिम् अतरत् एक स्पेसिफिक स्टेट्मेंट। अतः स्पेसिफिक स्टेट्मेंट तस्य समर्थनम् एक सामान्य स्टेट्मेंट, जनरल स्टेट्मेंट द्वारा करोति कविः। अनन्तरं साधर्म्यम् अस्ति। सः हनुमान् अपि अब्धिम् अतरत्, अनन्तरं महात्मानां दुष्करम् इति किमपि नास्ति, साधर्म्येन समर्थनं कृतमस्ति। अब्धिः इत्युक्ते सागरः, समुद्रः। अतरत् तरितवान्, लङ्, दुष्करम् इति इम्पासिबल्, असाध्यम् इति किमपि नास्ति। अन्य उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः, न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः। बहु परिचित एकः अस्ति श्लोकः, सुभाषितम्। अत्र उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः। केवलं कल्पनां कुर्मः चेत् कार्यं भवति वा? न भवति। यदा प्रयत्नं कुर्मः चेत् तदा एव कार्यं सिद्ध्यति, कार्यस्य सफलता भवति इति सामान्य उक्तिः। तद् स्पेसिफिक् कथं वदति इत्युक्ते, यद्यपि सिंहः वनराजा, तथापि किमपि मृगं तत्र तस्य मुखे न प्रविशन्ति, सिंहः अपि प्रयत्नं कृत्वा एव तस्य भोजनं प्राप्नोति। अतः प्रयत्नेन एव कार्यं साध्यं भवति इति अत्र विशेषद्वारा सिंहः, अनन्तरं तस्य मृग सर्वं विशेषः। अनन्तरम् उद्यमेन सिद्ध्यन्ति कार्याणि न मनोरथैः, तद् सामान्यं। सरसिजम् अनुविद्धं, यस्, सरसिजम् अनुविद्धं शैवलेनापि रम्यं, मलिनमपि हिमांशोः लक्ष्मीं तनोति, इयम् अधिकमनोज्ञा वल्कलेनापि तन्वी, किमिव हि मधुराणां मण्डनं नाकृतीनाम्।
तत्र पश्यतु सरसिजम् अनुविद्धं शैवलेनापि शैवल इत्युक्ते पाशी बीड्स् शैवलेन अनुविद्धम् इत्युक्ते सराउण्डेड् किं सरसिजं पद्मं तडागे surrounded by पासी by beads तथापि तद् रम्यं दृश्यते कमलं रम्यं दृश्यते तडागे मलिनम् अस्ति इति कारणात् तस्य शोभा मध्ये न्यूनता भवति वा इत्युक्ते न रम्यं दृश्यते एतत् सर्वं सरसिजम् अनुविद्धं शैवलेनापि शैवलेनापि तद् विशेषः अत्र सरसिजं पद्मं शोभते एक स्पेसिफिक् स्टेट्मेण्ट् अनन्तरं मलिनमपि हिमांशोः लक्ष्मीं तनोति पुनः अन्य एकं पदं हिमांशुः इत्युक्ते चन्द्रः चन्द्रस्य उपरि लक्ष्म अस्ति लक्ष्म इत्युक्ते मार्क्स् स्पाट्स् लक्ष्म कलङ्ग लक्ष्मन् प्रातिपदिकं लक्ष्म नपुंसकलिङ्गं लक्ष्म चन्द्रस्य उपरि लक्ष्म अस्ति इति कारणात् तस्य शोभा मध्ये किमपि हानिः अस्ति वा न लक्ष्मीं तनोति मलिनमपि हिमांशोः लक्ष्मेकमलिनं तद् अस्ति चेदपि चन्द्रः शोभते एव तदपि पुनः एक स्पेसिफिक् अनन्तरम् इयम् अधिकमनोज्ञा वल्कलेनापि तन्वी इयं तन्वी अत्र शकुन्तला इति चिन्तयतु सा यदा ऋषि आश्रमे आसीत् वने आसीत् सा वल्कलं धृतवती वल्कलम् इत्युक्ते तद् मर उरि तथापि सा बहु सुन्दरी आसीत् तन्वी वल्कलेनापि मनोज्ञा वेरी अट्राक्टिव् इयं मनोज्ञा अतः अत्र सर्वम् उक्तिः स्पेसिफिक् उक्तिः तस्य समर्थनं करोति कथं करोति किमिव हि मधुराणां मण्डनं नाकृतीनाम् इदानीम् आकृतीनां वित् फिगर् मधुराणाम् आकृतीनां स्वीट् फिगर् स्लिम् फिगर् तेषां मण्डनम् इति अलङ्कारः किमिव किम् आवश्यकम् अलङ्कारः नास्ति चेदपि सुन्दरी महिला सा रम्यं दृश्यते सुन्दरी महिला तस्य आभरणानि नास्ति चेदपि सा सुन्दरी भवति सुन्दरी महिला तस्याः किमपि अलङ्कारः नास्ति एतत् नास्ति उत्तम शाटिकां न धरति तथापि सा सुन्दरी एव अतः आकृतीनां मधुराणाम् आकृतीनां मण्डनम् इत्युक्ते विशेष अलङ्कारः किमिव आवश्यकता नास्ति इति तद् एक जनरल् स्टेट्मेण्ट् तेन द्वारा समर्थनं करोति अस्तु अनुविद्यते सराउण्डेड् बै तदेव सरजम् अनुविद्धं शैवल पाशी तदपि अत्र लिखितं शैवलेन विद्याभक्ति शैवल हिमांशु चन्द्रः लक्ष्म इत्युक्ते मार्क्स् लक्ष्मी ब्यूटी तन्वी अत्र तन्वी शकुन्तला इति काण्टेक्स्ट् वशात् அது சகுந்தலான்னு எப்படி கண்டுபிடிக்கிறீங்க அது அந்த ஸ்லோகம் அதுல இருந்து இது டேக்கன் ஃப்ரம் தட் சாகுந்தலம் அதுல எப்படி நீங்க சாகுந்தலான்னு தெரிஞ்சதுனால நீங்க சொல்றீங்க இல்லைன்னா சொல்ல முடியாது இல்லைன்னா தன்வின்னு வச்சுக்கோங்களேன் it shows young slim girl with young lady beautiful figure even if she is not dressed அழகுதான் that what he says even without any necklace or bangles a beautiful young lady is akriti asti she is beautiful so she is attractive तदेव वदति
அது சாகுந்தலான்னு நீங்க சொல்றீங்களேன்னு கேக்குறேன் இந்த வார்த்தையை சகுந்தல சொன்னால அது சாகுந்தலத்திலேருந்து இந்த ஸ்லோக உद्धృతः अतः शाकुन्तल धन्यवादः कालिदासस्य कृतिः अस्तु अत्र किमपि सन्देहः अस्ति वा बहु सुलभविषयः किन्तु अत्र पश्यतु केवलम् अत्र एक मालावत् अस्ति एक स्पेसिफिक् स्टेट्मेंट पुनः एक स्पेसिफिक् स्टेट्मेंट पुनः एक स्पेसिफिक् स्टेट्मेंट विशेष केवलं मालावत् विशेष तेषां सर्वेषाम् एकसमत्रम् एक एव स्टेट्मेंट द्वारा सः करोति இது எக்ஸாம்ல வந்து இது விசேஷ ஸ்டேட்மெண்டா அப்படின்னு கேட்பாங்களா எப்படி கேட்பாங்க மாட்டாங்க என்ன கேக்குறாங்கன்னு பாப்போம் अतः बहु सुलभं भवति परीक्षा मध्ये अर्थान्तरन्यास मध्ये कस्य किमर्थं समत्रं भवति तद् पृच्छति एव तद् किं स्पेसिफिक् किं जनरल् तदपि पृच्छति विशेषः कः सामान्यकः तदपि पृच्छति तद् वयं द्रष्टुं शक्नुमः इट्स् रिलेटेड टू सिंगल इंसिडेंट एंड इट्स विशेष इट्स अ जनरल स्टेटमेंट सामान्य उप्पु करिक्किरदु அப்படினா அது சாமானிய ஸ்டேட்மென்ட் மாதிரி अनन्तरं तत्र एकस्य अन्येन समर्थनं करणीयम् विशेषस्य विशेषेण समर्थनं सामान्यस्य सामान्येन समर्थनं तद् न अनुमति नास्ति अर्थान्तरन्यासमध्ये विपरीतमा पण्णணும் ரெண்டு டிஃபரண்டா இருக்கணும் तदेव आरम्भे एव उक्तम् अत्र प्रथमम् अत्र उक्तमस्ति किल सामान्य वा विशेष वा तत् अन्येन समर्थ्यते मम्मटः लिखितमस्ति अन्येन तद् पदम् इट् हैस् टु बी समर्थनं मस्ट बी थ्रू दी अदर वन கரெக்ட் அத மாதிரி அடுத்ததோட சம்பந்தப்பட்டு இருக்கணும் இன்னொன்னு கூட சம்பந்தப்பட்டு இருக்கணும் இல்ல if it is a general statement it has to be justified by a specific statement if it is a specific statement it has to be justified by a general statement अवगतं पुरियति पुनः पुनः एतद् अभ्यासान् पश्यामः चेत् उदाहरणानि पश्यामः चेत् सम्यक् भवति अनन्तरम् अग्रे अन्य एकं पश्यामः गुणवत् जनसंसर्गात् याति स्वल्पोऽपि गौरवं पुष्पमालानुषङ्गेन सूत्रं शिरसि धार्यते अत्र जनसंसर्गात् उत्तमजनानां संसर्गात् बै किं वदामः सङ्गेन याति प्राप्नोति स्वल्प अपि गौरवं स्वल्प इत्युक्ते सामान्य अपि गौरवं प्राप्नोति तद् जनरल् स्टेट्मेण्ट् सामान्य उक्तिः तद् समर्थयति कथं समर्थयति चेत् पुष्पमालानुषङ्गेन सूत्रं शिरसि धार्यते सूत्रम् इत्युक्ते क्वैन् तद् सामान्यतया महिलाः अथवा ईश्वरः वा तस्य उपरि नार पोडुवाङ्गला न किन्तु इदानीं नार सूत्रम् अत्र महिलानां शिरसि अथवा ईश्वरस्य शिरसि भवति कारणं किं पुष्पमालानुषङ्गेन अत्र पुष्पाणां सङ्गेन पुष्पमाला कृता इति कारणात् अत्र मध्ये विद्यमानसूत्रमपि अत्र उच्चस्थानं प्राप्नोति तदेव तद् विशेषः अतः पूर्व उक्त सामान्यस्य समर्थनं विशेषद्वारा करोति पूर्वं सः किम् उक्तवान् अत्र उत्तमजनानां संसर्ग अतः सम्बन्धः भवति चेत् तस्य कारणात् सामान्ये अपि अल्पः अपि गौरवं प्राप्नोति तदेव तमिळ् मध्ये अस्ति तदेव आमाम् अत्र उत्तमजनैः सह सम्पर्कः भवति चेत् सामान्ये अपि तस्य गौरवं मिलति he is judged by the company he keeps इति आङ्ग्लभाषायां वदति किल तदेव अत्र a man is judged by the company he keeps दुष्टैः सह तस्य सहवासः अस्ति चेत् सः उत्तममपि तस्य अधमः गौरवं न मिलति एक सामान्ये अपि विशिष्टजनानां पण्डितानां मध्ये तस्य सम्पर्कः अस्ति चेत् सामान्ये अपि सः गौरवं प्राप्नोति अस्तु बृहत् सहायः कार्यान्तं चोदनानपि गच्छति सम्भूय अम्बोधिम् अभ्येति महानद्या नगापगा
नगः नगः न गच्छति नगः न गच्छति इति नगः नगः इत्युक्ते पर्वतः पर्वतः कुत्रापि गच्छति वा न अतः नगः इत्युक्ते पर्वतः अपगः अप् इत्युक्ते जलम् अपगः जलं नयति अनन्तरं नदी शब्दः स्त्रीलिङ्गे इत्युक्ते अपगा जलं नयति इति अपगा अतः नदी अपगा इत्युक्ते नदी अनन्तरम् अगः इत्युक्ते पर्वतः नग अपगा नग इत्युक्ते पर्वत नदी इत्युक्ते हिल् स्ट्रीम्स् लघु हिल् स्ट्रीम्स् हिल् मध्ये भवति किल तद् तदेव अनन्तरं बृहत् सहायः कार्यान्तं चोदीयान् अपि गच्छति चोदीयान् इत्युक्ते सामान्यः बृहत् सहायः उत्तमजनानां सहायेन अथवा बलजनानां धार्मिकजना किमपि स्वीकरोतु बृहत् जनानां साहाय्यम् अस्ति चेत् तेन सः कार्यान्तं गच्छति कार्यान्तं it becomes fruitful यत् कार्यं सः साधयितुम् इच्छति सामान्यः तस्य पृष्ठभागे एक बलवान् अस्ति अथवा बलवन्तः जनाः सहायं कुर्वन्ति चेत् सः फलं प्राप्नोति तस्य समर्थनं करोति एतत् जनरल् स्टेट्मेण्ट् यस्य कस्यापि पृष्ठभागे पृष्ठबलम् अस्ति चेत् सः कार्यं साधयति इति सामान्य सूक्तिः अनन्तरं तस्य समर्थनं करोति कथम् अत्र पर्वत स्ट्रीम्स् हिल् स्ट्रीम्स् लघु भवति तद् कुत्र गच्छति समुद्रं गच्छति सर्व नदी समुद्रं प्रति गच्छति कारणं नदी एक स्त्रीलिङ्गशब्दः नदी समुद्रः पुल्लिङ्गशब्दः अतः नदीनां पतिः समुद्रः वाहिनीपतिः वाहिनी इत्युक्ते नदी तस्य पतिः अतः समुद्रस्य अन्य नाम वाहिनीपतिः अतः तत्र गच्छति अनन्तरम् एतद् बहु दूरे अस्ति समुद्रः तु बहु दूरे अस्ति अनन्तरं लघु लघु अस्ति तथापि समुद्रं प्राप्नोति केन कारणेन इदानीं ब्रह्मपुत्रा गङ्गा इति बृहत् नदीनां मेलनेन सहायेन सम्भूय मिलित्वा तद् सामान्य हिमा एतद् पर्वत लघु स्ट्रीम् मध्ये विद्यमान जलमपि समुद्रं प्राप्नोति इति एतद् विशेष तेन द्वारा एतद् समर्थनं करोति सामान्यजनाः अपि बृहत् कार्यं कर्तुं शक्नुवन्ति यदा पृष्ठभागे अन्य बलजनाः सन्ति चेत् तेषाम् अनुग्रहः अस्ति चेत् तेषां साहाय्यम् अस्ति चेत् तस्य समर्थनं करोति यथा सामान्य एक लघु पर्वत स्ट्रीम् नदी तद् बहुदूरे विद्यमान समुद्रं याति गच्छति कथम् इत्युक्ते तस्य पृष्ठभागे एतद् बृहत् नदी ब्रह्मपुत्रा गङ्गा इति नदी तेषां सहायेन तद् जलमपि तद् नयति इति अस्ति एतत् शिशुपालवधे अस्तु अग्रे गच्छामः निज दोषावृत मनसा मतिसुन्दरमेव भाति विपरीतम् निज दोषावृत मनसा मतिसुन्दरमेव भाति विपरीतम् पश्यति पित्तोपहतः शशिशुभ्रं शङ्खमपि पीतम् इदानीं पश्यतु पित्तोपहतः इत्युक्ते अत्र मञ्जकामालै येल्लो कलर् नेत्रद्वारा पश्यामः चेत् सर्वं पीतवर्णेन दृश्यते मञ्जकामालै इति एकः रोगः पित्तोपहतः तादृशः जान्डिस् अस्तु सः किं करोति शशिशुभ्रं शङ्खमपि पीतं पश्यति पित्तोपहतः तादृशरोगी जान्डिस्ड् पर्सन् सः शुभ्रम् इत्युक्ते वैट् तद् शशि शुभ्रम् अस्ति शङ्खः शङ्ग्
शुभ्रमस्ति तदपि सः पीतम् इति पश्यति, येल्लो इति पश्यति। एक स्पेसिफिक् स्टेट्मेण्ट्। पूर्वं किम् अस्ति? निज दोष आवृत मनसा। कीदृश इत्युक्ते दोषेण आवृत मनः, विकेट् पर्सन्, he always thinks तस्य चिन्तनमेव सम्यक् नास्ति। निज दोष आवृत मनसा मतिः तादृशबुद्धिः सः सुन्दरमेव भाति विपरीतं। यत् सुन्दरम् अस्ति तद् विपरीतं भाति, असुन्दरं भाति। यत्र तादृश दुष्टजनाः यत्र सौन्दर्यम् अस्ति तत्र असुन्दरं पश्यति, यत्र गुणः अस्ति तत्र दोषं पश्यति, विपरीतं पश्यति। कारणं किं? तस्य दृष्टिः तादृशम् अस्ति। दृष्टिः इत्युक्ते तस्य मनः, सः केट्टवन् केट्टदे नेनपान्। तदेव अत्र एक जनरल् स्टेट्मेण्ट्, सामान्य, तस्य समर्थनं करोति एक विशेषः। एकवारं कृष्णः अत्र दुर्योधनम् उक्तवान्। कृष्णः दुर्योधनम् उक्तवान्, इदानीं नगरे जनाः कथं सन्ति, एकवारं गत्वा दृष्ट्वा आगच्छतु इति। हस्तिनापुरनगरे नगरवासिनः कथं तेषां विषये वदतु इति। सः दृष्ट्वा आगतवान्, अनन्तरम् उक्तवान् सर्वे दुष्टाः, कोऽपि उत्तमः नास्ति इति उक्तवान्। अनन्तरम् अग्रिमदिने कृष्णः युधिष्ठिरम् उक्तवान्, गत्वा नगरजनाः कीदृशाः, भवान् एकवारं दृष्ट्वा आगच्छतु इति। सः तत्र अटनं कृत्वा आगत्य उक्तवान्, अत्र सर्वे उत्तमः, दुष्टः कोऽपि नास्ति इति, अत्र पश्यतु। तदेव अत्र उक्तमस्ति। दुर्योधनः सर्वत्र दुष्टं पश्यति इति कारणात् सर्वे दुष्टाः इति एव तस्य मनसि भवति। एषः सर्वत्र सम्यक् इति अस्ति इति उत्तमतया एव चिन्तनं करोति इति, सर्वे उत्तमाः इति युधिष्ठिरः वदति। अतः एव अत्र पित्तोपहतः, अत्र शशिः तु वैट् शुभ्रमस्ति, अनन्तरं शङ्खः अपि शुभ्रम् अस्ति, तथापि सः पित्तोपहतः जाण्डीस् पर्सन् अत्र पीतं पश्यति, येल्लो इति पश्यति। तादृशमेव स्वस्य मनसि दोषः कलङ्कः अस्ति चेत् सः यत्र सौन्दर्यम् अस्ति, यत्र गुणम् अस्ति, तत्रापि अगुणं पश्यति, तत्रापि असुन्दरं पश्यति इति सूक्तिः। अत्र पूर्वम् एक उक्तमस्ति, तद् सामान्यः, तस्य समर्थनं करोति, तद् विशेषः। अत्र किमपि सन्देहः अस्ति वा? कोऽपि प्रष्टुम् इच्छति चेत् पृच्छतु, अग्रे गच्छामः। अस्तु, गुणानामेव दौरात्म्यात् दुरीदुर्यो नियुज्यते। असञ्जात किणस्कन्धः, असञ्जात किणस्कन्धः सुखं स्वपिति गौर्गलिः। अत्र वैधर्म्येन समर्थनं, यावत् पर्यन्तं वयं साधर्म्येन समर्थनं दृष्टमते, अत्र वैधर्म्येन समर्थनं भवति। प्रथमम् अर्थम् अवगच्छामः। गुणानामेव दुर्यो युज्यते गौः। गौः अत्र चिन्तनं करोतु। अत्र शक् जानाति किल, तेन कारणेन एतत् तैलं निष्कासयति, ग्रामेषु ईदृशमस्ति। इदानीमपि नगरे अपि शक् एण्णे इति वदन्ति किल, तद् शक्। अत्र किं भवति, अत्र मध्ये एक यन्त्रं भवति, अनन्तरम् अत्र तस्य परितः एतद् एक गौः भ्रमणं करोति, तेन कारणेन तत्र सङ्कर्षणं भवति, अनन्तरं तैलं बहिः आगच्छति तिलतः। अत्र एक
गौः तद् सामान्यतया इदानीन्तनकाले मिशिन् पूर्वतनकाले गौः अत्र एकः ऋषभः सर्वदा भ्रमणं करोति तेन कारणेन अत्र तैलनिष्कासनं भवति एकः ऋषभः बहु उत्तमः अस्ति सम्यक् कार्यं करोति सम्यक् प्रातःकालतः सायङ्कालपर्यन्तं तद् कार्यं करोति चेत् स गुणवान् ऋषभः सः अपि पुनः पुनः अत्र युज्यते दुर्यः इत्युक्ते वाहनयोग्यः इति एकः अर्थः अथवा मुखत्तडि मध्ये दुरी आरम्भे अस्ति दुरी फ्रंट नियुज्यते मुखत्तडील यः ऋषभः सम्यक् कार्यं करोति तद् नियुज्यते सामान्यविषयः कार्यालयेषु अपि किं भवति यः कार्यं करोति तस्य कृते एव अधिकारी अधिककार्यं ददाति किल एषः कार्यं समर्थयति अथवा कार्यं शीघ्रं करोति उत्तमतया दोषरहितकार्यं भवति इति कारणात् तस्य उपरि अधिक लोड् मिलति तद् इदानीमपि वयं द्रष्टुं शक्नुमः एतद् जनरल् स्टेट्मेण्ट् अनन्तरम् एतद् अन्य एक स्पेसिफिक् स्टेट्मेण्ट् तेन द्वारा सः एतस्य समर्थनं करोति कविः गलिः इत्युक्ते ऋषभः विकट ऋषभः तद् बलम् अस्ति किन्तु कार्यं न करोति तदेव गलिः असञ्जातकिणस्कन्धः तस्य गलेः स्कन्धः तत्र किमपि मार्क् न भवति कारणं किं तद् लोड् न भवति किमपि कार्यं न कृतम् इति कारणात् तस्य स्कन्धस्य उपरि किमपि कलङ्गः नास्ति ग्रामे वयं पश्यामः चेत् ऋषभः अस्ति सर्वदा तद् वाहनं शकटवाहनं नयति इति कारणात् तस्य स्कन्धे कालीवर्णः भवति रणः भवति सर्वं भवति कारणं तद् वहति इति कारणात् अत्र एषः तु कोयिल् माड् तस्य उपरि तद् किमपि कार्यं न करोति कारणात् तस्य स्कन्धमध्ये किमपि मार्क् न भवति अतः असञ्जातकिणस्कन्धः गलिः सुखं स्वपिति सुखेन तद् निद्रां करोति किन्तु यदि गुणवान् अस्ति तद् किं करोति अत्र कार्यं करोति एषः गलिः दौरात्म्यात् इत्युक्ते तस्य दुष्टकारणात् दुष्टभावात् सः सुखं प्राप्नोति एकस्य समर्थम् अन्येन करोति एकस्य पासिटिव् सः उत्तमः गुणवान् इति कारणात् सः सर्वदा दूरी अनन्तरं तस्य तेन द्वारा एव कार्यम् अधिकं स्वीकुर्वन्ति जनाः इति एकवाक्यम् अनन्तरं तद् तस्य दोषाय भवति कारणं सः गुणवान् इति कारणात् अधिक लोड् स्वीकरोति इति अनन्तरं तस्य समर्थनं कथं करोति इत्युक्ते अन्य नेगेटिव् स्टेट्मेण्ट् एकः गलिः अस्ति सम्यक् सुखं स्वपिति निद्रां करोति कारणं दुष्टः इति कारणात् कार्ये असमर्थः कार्यं कर्तुं न इष्टः इति कारणात् अतः वैधर्म्येन अत्र समर्थनं भवति अवगतं वा अनन्तरं यस्यास्ति वित्तं स नरः कुलीनः महोदय அது அர்த்தமே புரியல மகோதயா மாடு செக்கு ஆமா செக்குல மாடு போட்டுதாமா அந்த காலத்து கிராமத்துல செக்குல எண்ணெய் எடுப்பாங்க அந்த மாடு ஒரு மாடு நல்ல வேலை செய்யுது திருப்பி அந்த மாட்டையே தான் போட்டுறான் இன்னொரு மாடு அது நல்ல பலம் இருக்கு ஆனா அது பூட்டின உடனே இங்க இழுக்கிறது அங்க இழுக்கிறது படுத்துக்கிறது அந்த முகத்தடியே உடைக்கிறது அப்ப திருப்பி அதை வந்து பூட்டுவானா இல்ல எது வாரத்தை இழுக்கிறதோ அதை பூட்டுவானா வாரத்தை இழுக்கிறது நல்ல மாடுங்கிறதுனால அது நிறைய அடி வாங்குறது அது நிறைய வேலை செய்யுது துஷ்ட மாடினது நல்லா தூங்குறது ஏன்னா அதை மறுபடியும் பூட்டுறது இல்லை அவனும் விட்டுடுறான் அதை இதை பூட்டினாக்க இருக்கிற மெஷினே உடைச்சிடுறது ததேவ அത്ര உக்தமஸ்தி அவகத்தான் அது வைதர்மியம் என்ன அர்த்தம் வைதர்மியம் என்னன்னு கேட்டா அங்க வேலை செய்யுது
அதுக்கு இவர் சமர்த்தனம் எப்படி பண்றாரு, வேலை செய்யாத வச்சு சமர்த்தனம் பண்றாரு. அதனாலதான் வைதர்மியம். அது புரியலன்னு விட்டுடுங்க, ஒன்னும் தப்பு இல்லை. அங்க வேலை செய்யுது மாடு, அத அந்த வேலை செய்யறதை எப்படி சமர்த்தனம் பண்றாருன்னா வேலை செய்யாத மாடை வச்சு சமர்த்தனம் பண்றாரு. ஒன் இஸ் பாசிட்டிவ், ஒன் இஸ் நெகட்டிவ். தட் இஸ் வை இட்ஸ் வைதர்மியா. பாக்கி அனுமான அப்தியம் அதரத்துங்கும் போது மகாஜனாக்கு என்ன பிரச்சனை, எல்லாம் ஒரே பாசிட்டிவ் ஸ்டேட்மெண்டா இருக்கு. அதே மாதிரி இவர் அநேக ரிஷிகி சமுத்திரம் பீத்தவான் அப்படின்னாக்கா அது மகாஜனாக சர்வம் கத்தும் சமர்த்தாக எல்லாம் பாசிட்டிவா போகும். இங்க அந்த ஸ்ட்ரீம் மாறுது. ஏன்னா காரணம் வைதர்மியம். இதெல்லாம் வைதர்மியம் எல்லாம் புரியணுங்கிற அவசியம் இல்லை. அஸ்து மகோதயா, இந்த குனிய குனிய குட்டுறது அப்படிமா அதேதான். வேலை செய்ய அதுக்கு வேலை கொடுத்துருப்பாங்க. செய்ய வீட்லயே அந்த மாதிரி தானே. யாரு வேலை செய்யற வேலைக்காரனுக்கு நிறைய வேலை கொடுக்கும். வேலை செய்யாதவன் அங்கங்க ஓபி அடிச்சுட்டு இருப்பான். அவன்கிட்ட கொடுத்தா கூட வேலையை கெடுத்துருவான்னு சொல்லிட்டு கொடுக்கறது இல்லை. அவன் அரட்டை அடிச்சுட்டு இருப்பான். காரியாலயம் சக்கரமா அத்தனை அத்தனை இதுல ஃபேக்டரிஸ் we can see it's a general, it's happening like that. இது உயர்வு நவிர்ச்சி அணின்னு ஒரேடியா புகழறது தானே இல்லையா? இல்ல, அது எனக்கு தமிழ் நான் படிக்கல. இங்க இது இஸ் நாட் ஹைப்பர்போல், இட்ஸ் அர்த்தாந்தர நியாச. குணானாம் ஏவ கௌராத்ம்யாத் துரி துர்யோ நியுஜ்யதே தஸ்ய ஸ்டேட்மென்ட் தஸ்ய சமர்த்தனம் கரோதி அத்ர. ஓகே ஓகே ஓகே. असंजात किणस्कंदक सुखम स्वपिति गौडलिहि. एतद् अर्थान्तरन्यास. एक स्टेटमेंट तस्य समर्थनम् अन्य स्टेटमेंट द्वारा करोति. ஆபீஸ்ல சொல்றாங்கல, வேலை செய்யறவனுக்கு வேலையை கொடு, வேலை செய்யறவனுக்கு சம்பளத்தை கொடுங்க. तदेव अस्तु. अन्य एकः ஒன்னு வேலை செய்யும், இன்னொன்னு வேலை காட்டும். अस्तु, एकमेव अस्ति, तद् वयं समापयामः. यस्यास्ति वित्तं स नरः कुलीनः स पंडितः स श्रुतवान् गुणज्ञः स एव वक्ता स च दर्शनीयः सर्वे गुणाः काञ्चनम् आश्रयन्ते. अत्र यस्य अस्ति वित्तं सः नरः कुलीनः, धनमस्ति धनवान्, सः कुलीनः उयर्ந்த குலமா कन्सिडर्ड, सः कुलीनः, सः पंडितः, सः किमपि न जानाति तदापि सः पंडितः, सः श्रुतवान्, सः वदति तद् सर्वे शृण्वन्ति, सः गुणज्ञः, सः गुणसम्पन्नः, सः एव वक्ता, इस् अ गुड स्पीकर, सः यत् यत् वदति सर्वे तद् शृण्वन्ति, सः दर्शनीयः, टु बी सीन्, सर्वे तं द्रष्टुं गच्छन्ति, सर्वगुणाः तत्र आरोपिताः भवन्ति. कस्य? यस्य नरस्य समीपे वित्तम् अस्ति, सः धनिकः अस्ति. कथं तस्य समर्थनं करोति? काञ्चनम् आश्रयन्ते, सर्वे अत्र स्वर्णं प्रति गच्छन्ति. तादृशमेव सर्वे जनाः धनिकं प्रति गच्छन्ति, धनिकम् आश्रयन्ते. अंडी पழைக்கிறாங்க अत्र धनिकர்கள், ரொம்ப ரிசோர்ஸ்ஃபுல் பர்சன், மந்திரின்னு வச்சாங்க. அது சக பண்டிதக நாஸ்தி, सः किन्तु सः पण्डितः, सदा तस्य तं द्रष्टुं गच्छन्ति जनाः, तद् सः यद् यद् वदति तद् शृण्वन्ति. अतः एकस्य पूर्वम् एक सामान्य उक्तिः, तस्य समर्थनं करोति, सर्वे काञ्चनम् आश्रयन्ते, स्वर्णम् आश्रयन्ते. एतद् भर्तृहरि शतके एतदस्ति. एतद् अवगच्छति किल, बहु सामान्यविषयः. एकः मनुष्यः तस्य धनमस्ति चेत् तस्य बहु प्रामुख्यं भवति, सः पण्डितः वा तस्य आदरः, अनन्तरं सः यत् वदति सर्वे शृण्वन्ति. किन्तु एषः तु वास्तविकरीत्या सः बुद्धुः, किन्तु धनिकः इति कारणात् सर्वे हसन्ति, सर्वे ताडनं कुर्वन्ति, सर्वं भवति किल. he gets more respect than what is due. तदेव अवगतं वा? एतत् सर्वं किमर्थम् इत्युक्ते अधिक अभ्यासः भवति चेत् स्पष्टं भवति. अनन्तरम् अस्माकं परीक्षा समये किमपि सामान्यविषये एव पृच्छन्ति, अतः तदा किमपि कष्टं न भवति. किमपि सन्देहः अस्ति चेत् पृच्छतु. सन्देहः अस्ति वा? किञ्चित् ओवर्शूट् अभवत्? उत्तमम् उत्तमं. श्वः वयं केवलम् पूर्वं वयं दृष्टवन्तः, पुस्तकपठनं तु अभवत् एव,
इदानीम् एक PDF तद् श्लेषालङ्कार तदनन्तरं वयं छन्दविषये पठामः अग्रिमः छन्दः श्वः वयं छन्दविषये अपि आरम्भं कुर्मः छन्दशास्त्रं किमपि सन्देहः पृच्छतु नो चेत् वयं समापयामः अस्तु समापयामः कोऽपि शान्तिमन्त्रं वदति वा सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः